संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणती यदा दत्ते दोषाद् गुणमखिलम् अध्यापय इव समुन्मिलत्संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणती यदा दत्ते दोषाद् गुणमखिलम् अध्यापय इव समुन्मिलत्संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणती यदा दत्ते दोषाद् गुणमखिलम् अध्यापय इव समुन्मिलत्संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणती यदा दत्ते दोषाद् गुणमखिलम् अध्यापय इव समुन्मिलत्संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणती यदा दत्ते दोषाद् गुणमखिलम् अध्यापय इव समुन्मिलत्संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणती यदा दत्ते दोषाद् गुणमखिलम् अध्यापय इव समुन्मिलत्संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणती यदा दत्ते दोषाद् गुणमखिलम् अध्यापय इव समुन्मिलत्संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणती यदा दत्ते दोषाद् गुणमखिलम् अध्यापय इव समुन्मिलत्संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणती यदा दत्ते दोषाद्
गुणमखिलम् अध्यापय इव।